परिद्यावा पृथिवी द्यावा पृथिवी परिद्यावा पृथिवी सद्यः सद्यो द्यावा पृथिवी परिद्यावा पृथिवी सद्यः द्यावा पृथिवी सद्यः सद्यो द्यावा पृथिवी द्यावा पृथिवी सद्ययित्वेत्वा सद्यो द्यावा पृथिवी द्यावा पृथिवी सद्ययित्वा द्यावा पृथिवी इति द्यावा पृथिवी सद्ययित्वेत्वा सद्यः सद्ययित्वा परित्वा सद्यः सद्ययित्वा यित्वा परित्वेत्वा परिलोकान् लोकान् परित्वेत्वा परिलोकान् लोकान् परिलोकान् परिलोकान् लोकान् लोकान् परिदिशो दिशः परिलोकान् लोकान् परिदिशः परिदिशो दिशः परिदिशः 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 दिशः परिदिशो दिशः परिस्वः परिदिशो दिशः परिस्वः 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 स्वरिति स्वः ऋतस्य तन्तुं तन्तुमृतस्य तन्तुं विततं तन्तुमृतस्य तन्तुं विततं तन्तुं विततं तन्तुं विततं विचृत्य विततं तन्तुं विततं विचृत्य विततं विचृत्य विततं विचृत्य तद्विचृत्य विततं विचृत्य तत् विततमिति विततं विचृत्य तद्विचृत्य तदपश्यतद्विचृत्य तदपश्यत् विचृत्येति विचृत्य तदपश्यत्तदपश्यत्तदपश्यत्तदपश्यत्तदपश्यत्तत् अपश्यत्तदभवदभवत्तदपश्यदपश्यत्तदभवत् तदभवदभवत्तदभवत्तदभवत्तदभवत्तत् अभवत्तदभवदभवत्तदासीदासीत्तदभवदभवत्तदासीत् तदासीदासीत्तदासीत् आसीदित्यासीत्